ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते रुद्राय भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः वसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्यरद्यया वायुवस्वारश्मिपतयः मरीचात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रवत्वाय मे सुता महानाम्नीर्महामानाः महसो महसस्वः देवेः पर्जन्यसुवरीः पुत्रवत्वाय मे सुता अपास्नुष्णिमपारक्षः अपास्नुष्णिमपारघम् अपा आघ्रामपचावर्त्यम् अपदेवीरितोहिता वज्रं देवीरचितागुश्च भुवनं देवसुवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत शिवानस्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृढीका सरस्वती माते व्योमसन्दृशे स्मृतिप्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विधास्यते सूर्यो मरीचिमाधत्ते सर्वस्माद्भुवनादधि तस्याः पाकविशेषेण स्मृतं कालविशेषणं नदीभप्रभवात् काचित् अक्षय्या स्यन्दते यथा तान्नद्योऽपि समायन्ति सोरुस्सती न निवर्तते एवं नानासमुत्थानाः काला संवत्सरगश्रिताः अनुशश्च महसश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरं विद्यात् तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढप्रदृश्यते संवत्सरप्रत्यक्षेण नाधिसत्त्वप्रदृश्यते पटरो विक्लिधपिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगुं हि शिरो नानामुखे कृत्स्नं तद्रुतलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितन्त्वेव दिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रन्ते अन्यद्यजतन्ते अन्यतु विषुरूपे अहनीद्यौरिवासि विश्वाहिमाया अवसिस्वधावः भद्राते पूषन्निहरातिरस्त्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यात्
एतद्वै संवत्सरस्य प्रियतमगुं रूपं योऽस्य महानद्द उत्पश्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दद्यात् साकञ्जानागुं सप्तदमाहुरेकजं षडुध्यमा ऋषयो देवजा इति तेषामिष्ठानि विहितानि धामसः स्तात्रे रेजन्ते विकृतानि रूपसः को नु मर्या अमिधितः सखा सखायमब्रवीत् जहाको अस्मधीशते यस्तित्याजसखिविदगुं सखायं न तस्य वाच्यविभागो अस्ति यदीगुं शृणोत्यलकगुं शृणोति न हि प्रवेद सुकृतस्य पन्थामिति ऋतुर्ऋतूनानुद्यमानः विननादाभिधावः षष्टिश्चत्रिगुंसकावल्गाः शुक्लकृष्णौ शशाष्टिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः त्रैशकृत्प्रथमस्मृतः अमूनादयतेत्यन्यान् अमोघश्च परिरक्षतः एतावाच प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः ऋतूनान्तन्निबोधत शुक्लवासा रुद्रगणः ग्रीष्मेनावर्तते सः निजहन् पृथिवीगुं सर्वां ज्योतिषा प्रतिख्येन सह विश्वरूपानिवासा गुंसि आदित्यानान्निबोधत संवत्सरेणं कर्मफलं वरुषाभिर्ददता गुंसः अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेन आव्यधयन्निव रुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव श्याम्यतश्चास्य चक्षुषि या वै प्रजा भृग्गस्यन्ते संवत्सरात्ता भृग्गस्यन्ते या प्रतितिष्ठन्ति संवत्सरेता प्रतितिष्ठन्ति वर्षाभ्य इत्यर्थः अक्षिदुःखोत्थितस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाध्यनन्नास्ति ऋभूनान्तन्निबोधत कनकाभानिवासा गुंसि अहतानि निबोधत अन्नमश्नीतमृज्मीत अहं वो जीवनप्रदः एतावाच प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिधोन्वन्तो विघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषुमुखमिव सन्नद्धाः सहददृशेः अपद्वस्तैर्वस्तिवर्णैरिव विशिखासक्कपर्धिनः अक्रुद्धस्य योऽस्यमानस्य क्रुद्धस्येव लोहिणी हेमतच्चक्षुषे विद्यात् अक्ष्णयोः क्षिपणोरिव दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे एतावाच प्रवदन्ति वैद्युतो यान्ति शैशिरीः ता अग्निपवमान अन्वैक्षत इह जीविकामपरिपश्यन् तस्यैषा भवति इहेह वस्वतपसः मरुतः सूर्यत्वचः शर्मसप्रथा आवृणे अतिताम्रानिवासा गुंसि अष्टिवज्रिशतग्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृकच्चन विद्यते दिव्यस्यैकादनुराट्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्जामसिनः स्वयं तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते एतदेव शय्योर्भारस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुराट्निः शिरवुत्पिपेष सप्रवर्ग्यो भवतु
तस्माद्यः स प्रवर्गेण यज्ञेन यजते रुद्रस्य सचिरप्रतिदधाति नैनगुं रुद्र आरुको भवति य एवं वेद अत्योर्ध्वाक्षोतिरश्चातु शिशिरप्रदृश्यते नैव रूपन्न वासा गुंसि न चक्षुप्रतिदृश्यते अन्योन्यन्तु न यज्ञस्रातः सतः तद्देवलक्षणं लोहितोर्निशाशीर्ष्णिः सूर्यस्योदयनं प्रति त्वं करोषिण्यञ्जलिकां त्वं करोषि निजानुकामेऽन्यञ्जलिकाम् अमीवाचमुपासतामिति तस्मै सर्वऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मण आप्नोति य एवं वेद सकल संवत्सर एतैः सेनानी विस्सह इन्द्राय सर्वान् कामान् विवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुं सुमतिमतिष्ठतु ययानः कृष्णो दशभिः सहस्रैः आवर्तमिन्दः सच्यादमन्तम् उपस्नुहितं ऋमणामदध्रामिति एतयैवेन्द्रस्थला वृक्षा सह असुरान् परिवृच्छति पृथिव्यगुं सुमति तामन्ववस्थितः संवत्सरो दिवञ्च नैवं विदुषाचार्यान्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति प्रस्यते स्वर्गाल्लोकात् यद्ऋतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अदवोद्वगुंसनिर्वचनाः आरोगो भ्राजपटरपतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति कस्यवोऽष्टमः समहामेरुन्न जहाति तस्यैषा भवति यत्ये शिल्पं कस्य परोचनावतु इन्द्रियावत् पुष्कलं चित्तभानु यस्मिन् सूर्या अर्पिता सप्तसाकं तस्मिन् राजानमदि विश्रयेममिति ते अस्मै सर्वे कस्यपा ज्योतिर्लभन्ते तान् सोमः कस्यपादधि निर्धमति भ्रष्टाकर्मकृति वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्या प्राणाः सूर्या इत्याचार्याः अपश्यमहमेताः सप्तसूर्यानिति पञ्चकर्णो वास्यायनः सप्तकर्णश्च प्लाक्षिः आनुश्रविक एव नौ कस्यप इति उभौ वेदयिते न हि सेकुमिव महामेरुं गन्तुम् अपश्यमहमेतः सूर्यमण्डलं परिवर्तमानं गार्ग्यप्राणत्रातः गच्छन्तमहामेरुम् एकञ्च जहतं भ्राजपटरपतङ्गानि हनि तिष्ठन्नातपन्ति तस्मादिह तप्त्रितपाः अमुत्रेतरे तस्मादिह तप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पतिभिर्दक्षिणावानौ ते अस्मै सर्वे कृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तर्द्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नाना सूर्याः सप्तहोतारऋद्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राजऋतून् करोति एतयैवावृता सहस्रसूर्यताय इति वैशम्पायनः तस्यैषा भवति यद्याव इन्द्रते शतगुं शतं भूमिः उत स्युः नत्वा वज्रं सहस्रगुं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वादृतूनां नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टातवोर्ध्वं तेषामेषा भवति
चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राध्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्तुषश्चेति क्वेदमभ्रन्निविशते वायगुं संवत्सरो दिवञ्च क्वाह क्वेयं देवरात्रिं क्व मासा ऋतवस्रिताः अर्धमासा मुहूर्ताः निमेषास्तुटिभिः सह क्वे मा आपो निविशन्ते यदीतो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्राण्यपप्रपद्यन्ते विद्युः सूर्ये समाहिता अनवर्णे इमे भूमि इयञ्चासौ चरोदसी किग्गस्युतत्रान्तराभूतं येनेमे विद्रुते उभे विष्णुना विद्रुते भूमि इति वत्सस्य वेदना इदावती धेनुमतेः भूतं सूयवसनी मनुषेदसस्ये व्यष्टब्नाद्रोदसी विष्णवेते दाधर्दपृथिवीमभितो मयूखैः किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्दारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्दारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणं पृच्छामि त्वापरं मृत्युम् अवमं मध्यमं चतुं लोकं च पुण्यपापानाम् एतत्पृच्छामि सम्प्रति अमुमाहुः परं मृत्युं पवमानं तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगा परं मृत्युं पापाः सह्यन्ति सर्वदा आभोगास्त्वेव सह्यन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति श्रुतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्ता सतो गृहाणु कस्यपादुदिताः सूर्याः पापानिघ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः ते शरीरा प्रपद्यन्ते यदा पुण्यस्य कर्मणः अपान्यपादकेशासः तत्र ते योनिजा जनाः नृत्वा पुनर्मृत्युमापद्यन्ते अध्यमानाः स्वकर्मभिः असातिकाक्रिमय इव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति य एवं वेद सकल्वैवं विद्ब्राह्मणः दीर्घश्रुत्तमो भवति कस्य पश्यातिथि सिद्धगमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिर्ह दीर्घश्रुत्तमः इन्द्रस्य घर्मो अधितिरिति कस्य वप्पस्य को भवति यः सर्वं परिपश्यतीति सौक्ष्म्यात् अदाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेनय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् योऽद्यस्मज्जुहुराणमेनः भूयिष्ठान्ते नमवक्तिं विदेमेति अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिरादाश्च सप्तमः विसत्पेवाष्टमोऽग्नीनां एतेष्टौ वसवः क्षिता इति यदद्वेवाग्नेरच्चिर्वर्णविशेषाः नीलाश्च पीतकाश्चिच्चेति अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमाना व्यवदाताः याश्च वासुकि वैद्युताः
रजता परुषा स्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हि नस्ति य एवं वेद सहोवाच व्यासपाराशर्यः विद्युद्वदमेवाहं मृत्युमयेच्छमिति न त्वकामगुं हन्ति य एवं वेद अधगन्धर्वगणाः स्वानभ्राट् अङ्गारिर्बम्भारिः अस्तः सुहस्तः कृशानुर्विश्वावसुः मूर्धन्वान् सूर्यवच्चाः कृतिरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवागरगिरः नैनङ्गरो हि नस्ति य एवं वेद गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अधनिगतव्याख्याताः ताननुक्रमिष्यामः वराहवस्वतपसः विद्युन्महसो धूपयः स्वापयो गृहमेधाश्चेत्येते ये चेमेशिमि विद्विषः पर्जन्याः सप्तपृथिवीमभिवर्षन्ति वृष्टिभिरिति एतयैव विभक्तिविपरीताः सप्तभिर्वाथैरुदीरिताः अमून् लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिं पर्जन्याजन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्तासः ब्रह्मणा वीर्यावतां शिवा न प्रदिशो दिशः तच्चयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्त्वद्विपदे चञ्चतुष्पदे सोमपा असोमपा इति निगतव्याख्याताः सहस्रवृतियं भूमिः परं व्योमसहस्रवृतो अश्विना भुज्योना सत्यां विश्वस्य जगतस्पति जाया भूमिः पतिर्व्योमा मिथुनन्ता अतुर्यतुः पुत्रो बृहस्पतिरुद्रः सरमा इति स्त्रीपुमं शुक्रं वा मन्यद्यजतं वा मन्यतु विषुरूपे अहनीद्यौरिवस्तः विश्वाहिमाया अवदस्वदावन्तौ भद्रावां पोषणा विहरातिरस्तु वासात्यौ चित्रौ जगतो निधानौ द्यावा भूमि शरदः सगुंसकायौ तावस्विना रासभा स्वाहवं मे सुवस्पति आगतगुं सूर्यया सह युग्रोहभुज्युमस्विनोदमेघे रयन्न कश्चिन्ममृवाम् अवाह तमोहतुर्नौभिरात्मन्वतेभिः अन्तरिक्षप्रद्भिरबोधकाभिः तिस्रः क्षपस्थिरः तिव्रजिद्भिः नासत्या भुज्युमुहतु पतङ्गैः समुद्रस्य धन्वन्नार्ध्रस्य पारे त्रिभिरथैः शतपद्भिः षडस्वैः सवितारं विधन्वन्तम् अनुबध्नाति शाम्बरः आपपूरुषम्बरश्चैव सवितारे पशो भवतु यगुंसुतृप्तं विदित्वैव बहुसोमगिरं वसि अन्वेदितुग्रो वक्रियान्तम् आयसो यान् सोमतृप्सुषु ससङ्ग्रामस्तमोद्योत्योतः वाचोघापिपाति तत् स तद्गोविस्तवात्येत्यन्ये रक्षसानन्विताश्च ये अन्वेति परिवृत्यास्तमोद्योतये
भक्तः एवमेतौस्तो अश्विना ते एतेऽद्युपृथिव्योः अहरहर्गर्भं दधादे तयोरेतौ वत्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अन्योऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उत्तश्च वैद्युतश्च अग्निर्वृत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्माचनीहारश्च वृत्रस्योष्मा वैद्युतस्य नीहारः तौ तावेव प्रतिपद्येते सेयगुं रात्रिगर्भिणी पुत्रेण संवसति तस्या वा एतदुल्भणं यद्रात्रौ रश्मयः यदा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणं प्रजयिष्णुप्रजया च पशुभिश्च भवति य एवं वेद एतमुद्यन्तमपि यन्तं चेति आदित्यः पुण्यस्य वत्सः अदपवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते पितैषां प्रत्नो अभिरक्षते व्रतं महःसमुद्रं वरुणस्तिरोददे धीरा इच्छेकुरुद्धनुरेश्वारभं पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नतदामो अश्नुते श्रुता स यद्वहन्तस्तः समासत ब्रह्मादेवानाम् असतः सद्येततक्षुः ऋषयः सप्तात्रिश्च यतो सर्वे त्वयो अगस्त्यश्च नक्षत्रैः सङ्कृतो वसन्नो अदसवितस्या वा स्वस्या वर्तिकामस्य अमीयरुक्षा निहिता स उच्च नक्तन्ददृशे गृहचिद्दिवेयुः अदब्दानि वरुणस्य व्रतानि विशाखश्चन्द्रमा नक्षत्रमेति तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् तत्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि अपागोहत सवितातृवीनो सर्वान् दिवो अन्धसः नक्तन्तान्यभवन्दृशे अस्तवस्ना सम्भविष्यामः नाम नामैव नाम मे न पुगुंसगुम्पमाग्यस्त्रस्मि स्थावरोऽस्म्यदजङ्गमः यजेक्षियष्टाहे च मया भूतान्ययक्षत पशवो मम भूतानि अणुवन्द्योऽस्म्यहं विभुः स्त्रियः सतीः ता उमे उपगुंस आहुः पश्य दक्षन्वान्न विचेतदन्धः कविर्यः पुत्रः स इमाचिकेत यस्ताभिजानाः सवितुः पिता सतु अन्धो मणिमविन्दतु तमनङ्गुलिरावयतु अग्रीवप्रत्यमुञ्चतु तमजिह्वा अशश्चत ऊर्ध्वमूलमवाक्चाखं वृक्षयो वेद सम्प्रति न स जातु जनश्रद्धध्यातु मृत्युर्मामारयादितिः अहितगुं रुदितं गीतं वीणापनवलासितं मृतं जीवं च यत्किञ्चित् अङ्गानि स्नेव विद्धि तत् अतृष्यगतृष्यध्यायतु अस्माच्छाता मे विधूचरन् पुत्रो निरृत्या वै देहः अचेतायश्च चेतनः सतं मणिमविन्धतु सोऽनङ्गुलिरावयतु सोऽग्रीवप्रत्यमुञ्चतु सोऽजिह्वो असश्चत नैतमृषुं विदित्वा नगरं प्रविशेतु यदि प्रविशेतु मिथौ चरित्वा प्रविशेतु तत्सम्भवस्य व्रतम् आतमग्नेरदं तिष्ठ एकास्त्वमेकयोजनम् एकचक्रमेकदूरं
वा दध्राजि गतिं विभो नरिष्यति नौ यदते नास्याक्षो यातु सज्जति यच्वेतान् रेहितागुश्चाग्नेः तदेयुक्त्वादितिष्ठति एकया शदशभिश्च स्वभूते द्वाभ्यामिष्टये विगुंसत्या च त्रिशभिश्च वहसे त्रिगुंसता च नयद्दिर्वाय विहता विमुञ्च आतनुष्वप्रतनुष्व उद्धमाधमसन्धमाम् आदित्ये चन्द्रवर्णानां गर्भमादेहि यः पुमान् इतः सिक्तगुं सूर्यगतं चन्द्रमसेरसङ्कृधिं वारादञ्जनयाग्रेऽग्निं य एको रुद्र उच्यते असङ्ख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधताम् आमन्त्रैरिन्द्रहरिभिः याहि मयूररोमभिः मा त्वा केचिन्नये मुरिन्नपासिनः ददन्वेवता इहि मामन्त्रैरिन्द्रहरिभिः यामि मयूररोमभिः मा केचिन्नये मुरिन्नपासिनः निदन्वेवताम् इमीम् अणुभिश्च महद्भिश्च निगृह्स्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्राय हि सहस्रयुको अग्निर्विभ्राष्ठिवसनः वायुस्वेतसि कद्रुकः संवत्सरो विशो वर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगुं सुब्रह्मण्यो इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषणस्वस्य मेने गौरावस्कन्दिन्नहल्यायै जारां कौशिकब्राह्मणगौतुमभ्रुवाणाम् अरुणास्व इह गताः वसवपृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्रास्वास्ताम्ररदाः ताम्रवर्णास्तदासिताः दण्डहस्ताः कादग्धतः इतो रुद्राः पराङ्गताः उक्तगस्तानं प्रमाणं च पुरयिता बृहस्पतिश्च सविता च विश्वरूपैरिहागतां तदेनोदकवर्त्मनाम् अप्सुसा इति तद्वयोः उक्तो वेशो वासागुंसिषां कालावयवानामृतप्रतीज्यां वासात्या इत्यस्विनोः ओन्तरिक्षे शब्दं करोतीति वासिष्ठौ रोहिणो मीमागुंसां चक्रे तस्यैषा भवति वास्रेव विद्युतिति ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु अष्टयोऽन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु अष्टयोनीमष्टपुत्राम् अष्टपत्नीममोन्दिवम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु सुत्रामाणं महीमूषु अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वः परि देवाम् उपप्रैः सप्तभिः परामार्ताण्डमास्यतो सप्तभिः पुत्रैरदितिः उपप्रैर्पूर्यं युगं प्रजायै मृत्यवे ततो परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वाग्गुश्चेत्येते हिरण्यगर्भो हगुंसः सुशिषथो ब्रह्मजज्ञानं तदित्पदमिति गर्भप्राजापत्यः अदपुरुषः सप्तपुरुषः योऽसौ तपन्नुदेति स
सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामापसूनां मम प्राणानादायोदगाः असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामापसूनां मम प्राणानादायास्तङ्गाः असौ ह्य आपूर्यति स सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजायामापसूनां मम प्राणैरापूरिष्टः असौ योपक्षीयति स सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजायामापसूनां मम प्राणैरपक्षेष्टः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरवप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृतमोऽसृपताम् इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपतमोऽसृपताम् इम ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपतमोऽसृपताम् अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपमोऽसृपाम् इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपमोऽसृपाम् इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपमोऽसृपाम् ॐ भूर्भुवस्वः एतद्वोमिथुनं माणो मिथुनगुं रेड्वम् अदादित्यस्याष्टपुरुषस्यां वसूनामादित्यानागुस्थाने स्वरे साभाणीं रुद्राणामादित्यानागुस्थाने स्वरे साभाणीं आदित्यानामादित्यानागुस्थाने स्वरे साभाणीं सदागुं सत्यानाम् आदित्यानागुस्थाने स्वरे साभाणीं अभिधोन्वताभिघ्नतां वातवतां मरुताम् आदित्यानागुस्थाने स्वरे साभाणीं ऋभूणामादित्यानागुस्थाने स्वरे साभाणीं विश्वेशां देवानाम् आदित्यानागुस्थाने स्वरे साभाणीं संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वरे साभाणीं ॐ भूर्भुवस्वः रश्मयो वो मिथुनं माणो मिथुनगुं रेड्वम् आरोगस्य स्थाने स्वरे साभाणीं राजस्य स्थाने स्वरे साभाणीं पटरस्य स्थाने स्वरे साभाणीं पतङ्गस्य स्थाने स्वरे साभाणीं स्वनरस्य स्थाने स्वरे साभाणीं ज्योतिषीमतस्य स्थाने स्वरे साभाणीं विभासस्य स्थाने स्वरे साभाणीं कश्यपस्य स्थाने स्वरे साभाणीं ॐ भूर्भुवस्वः आपो वो मिथुनं मानो मिथुनगुं रेड्वम् अदवायोरेकादशपुरुषस्यैकादशस्त्रैकस्यां प्रभ्राजमानानागुं रुद्राणागुस्थाने स्वरे साभाणीं विवदातानागुं रुद्राणागुस्थाने स्वरे साभाणीं वासुकिवैद्युतानागुं रुद्राणागुस्थाने स्वरे साभाणीं रजतानागुं रुद्राणागुस्थाने स्वरे साभाणीं परुषाणागुं रुद्राणागुस्थाने स्वरे साभाणीं श्यामानागुं रुद्राणागुस्थाने स्वरे साभाणीं कपिलानागुं रुद्राणागुस्थाने स्वरे साभाणीं अतिलोहितानागुं रुद्राणागुस्थाने स्वरे साभाणीं ऊर्ध्वानागुं रुद्राणागुस्थाने स्वरे साभाणीं औपतन्तानागुं रुद्राणागुस्थाने स्वरे साभाणीं वैद्युतानागुं रुद्राणागुस्थाने स्वरे साभाणीं प्रभ्राजमानीनागुं रुद्राणीनागुस्थाने स्वरे साभाणीं विवदातीनागुं रुद्राणीनागुस्थाने स्वरे साभाणीं
वासुकी वैद्यती नागं रुद्राणी नागस्थाने स्वदेशा वाणीं रजता नागं रुद्राणी नागस्थाने स्वदेशा वाणीं परुषा नागं रुद्राणी नागस्थाने स्वदेशा वाणीं श्यामा नागं रुद्राणी नागस्थाने स्वदेशा वाणीं कपिला नागं रुद्राणी नागस्थाने स्वदेशा वाणीं अतिलोहिती नागं रुद्राणी नागस्थाने स्वदेशा वाणीं ऊर्ध्वा नागं रुद्राणी नागस्थाने स्वदेशा वाणीं अवपतन्ती नागं रुद्राणी नागस्थाने स्वदेशा वाणीं वैद्युती नागं रुद्राणी नागस्थाने स्वदेशा वाणीं ॐ भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनगुं रेढ्वम् अघाग्नेरष्टपुरुषस्य अग्ने पूर्वदिश्यस्य स्थाने स्वदेशा वाणीं जातवेदस उपदिश्यस्य स्थाने स्वदेशा वाणीं सहोजसो दक्षिणदिश्यस्य स्थाने स्वदेशा वाणीं अजिरा प्रभवपदिश्यस्य स्थाने स्वदेशा वाणीं वैश्वानरस्य परदिश्यस्य स्थाने स्वदेशा वाणीं नर्यापसोपदिश्यस्य स्थाने स्वदेशा वाणीं पङ्क्तिराधसबुदग्दिश्यस्य स्थाने स्वदेशा वाणीं विसर्पिन उपदिश्यस्य स्थाने स्वदेशा वाणीं ॐ भूर्भुवस्वः दिशो वो मिथुनं मानो मिथुनगुं रेढ्वम् दक्षिणपूर्वस्यां दिशि विसर्पी नरकः तस्मान्न परिपाहि दक्षिणापरस्यां दिश्य विसर्पी नरकः तस्मान्न परिपाहि उत्तरपूर्वस्यां दिशि विषादी नरकः तस्मान्न परिपाहि उत्तरापरस्यां दिश्य विषादी नरकः तस्मान्न परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि चतक्रतवित्येते इन्द्रघोषावो वसुभिः पुरस्तादुपदधतां मनोजवसो वपितृर्दक्षिणत उपदधतां प्रचेतावो रूपैं प्रचेतावो रुद्रैः पश्चादुपदधतां विश्वकर्मा व आदित्यैरुत्तरत उपदधतां त्वष्टावो रूपैरुपरिष्टादुपदधतां संज्ञानं वः पश्चादिति आदित्यः सर्वोऽग्निपृथिव्यां वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवाह्यग्नि एवाहि वायो एवाहि इन्द्रं एवाहि पूषन् एवाहि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्दयां वायुवस्वारश्मिपतयः मरीचात्मानो अद्रुहः देवीर्भुवनसूवरीः पुत्रवत्वायमे सुतां महानाम्नीर्महामानाः महसो महसस्वः देवी पर्जन्यसूवरीः पुत्रवत्वायमे सुताम् अपास्नुष्णिमपारक्षः अपास्नुष्णिमपारघम् अपा आघ्रामपचावर्त्यम् अपदेवीरितोहितां वज्रं देवीरचीतागुश्चां भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशतां भद्रं करिणे विशृणुयाम देवाः भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्च ऋषयो वातरसनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशी योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद
योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यनुक्ताम् अपागुं रसमुदयगुं सन् सूर्ये शुक्रगुं समावृतम् अपागुं रसस्य यो रसः त्वं वो गृह्णामित्युममिति इमे वै लोका अपागुं रसः ते मुस्मिन्नादित्ये समावृताः जानुदग्निमुत्तरवेदें खात्वा अपां पूरयित्वा गुल्पदग्निं पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सग्स्थैर्यां तस्मिन् विहायसे अग्निं प्रणीयोपसमादाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सुह्ययं चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभितयेत अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अधो आहुः सर्वेषु यज्ञक्रतुष्विधिं ये तद्दस्मवा आहुष्यन्निलाः कमग्निञ्चुनुते सत्रियमग्निञ्चिन्वाणः संवत्सरं प्रत्यक्षेण कमग्निञ्चुनुते सावित्रमग्निञ्चिन्वाणः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चुनुते नासिकेतमग्निञ्चिन्वाणः प्राणान् प्रत्यक्षेण कमग्निञ्चुनुते चातुर्होत्रयमग्निञ्चिन्वाणः ब्रह्मप्रत्यक्षेण कमग्निञ्चुनुते वैश्वसृजमग्निञ्चिन्वाणः शरीरं प्रत्यक्षेण कमग्निञ्चिनुते उपानुवाक्यमासुमग्निञ्चिन्वाणः इमान् लोकान् प्रत्यक्षेण
कमग्निञ्चुनुते इममारुणकेतुकमग्निञ्चिन्वाणयिति य एवासौ यतश्चामतश्चावितिपाति तमिति यो अग्नेर्मिथूया वेद मिथुनवान् भवति आपो वा अग्नेर्मिथूया मिथुनवान् भवति य एवं वेद आपो वा इदमासंसलिलमेव स प्रजापतिरेकः पुष्करपर्णे समभवत् तस्यान्तर्मनसि कामः समवर्तत यदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेशाभ्यनुक्ता कामस्तदग्रे समवर्ततादि मनसो रेतप्रथमै यदासीत् सतो बन्धुमसति निरविन्दन् प्रतिप्रतिश्या कवयो मनीषेति उपैनन्तदुपनमति यत्कामो भवति य एवं वेद सतपोतप्यत सतपस्तप्त्वा शरीरमधूनुता तस्य यन्मागुं समासीत् ततोरुणाकेतवो वातरशना रसवदतिष्ठन् येन खाहं ते वैकानसं ये बालां ते बालखिल्यां यो रसः सोपाम् अन्तरतः कूर्मं भूतगुं सत्पन्तं तमब्रवीत् मम वैद्बुग्मागुंसं समभूतुं नेत्यब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपातं भूत्वोदतिष्ठतु तमब्रवीत् त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति इत आदायापः अञ्जलिना पुरस्तादुपादधात् एवाह्येवेति तत आदित्य उदतिष्ठतु सा प्राचीदिखुम् अधारुणकेतुर्दक्षिणत उपादधात् एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणादिखुम् अधारुणकेतुः पश्चादुपधात् अधारुणकेतुः पश्चादुपादधात् एवाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीदिकुम् अधारुणकेतुरुत्तरत उपादधात् एवाहीन्द्रेति ततो वा इन्द्रवुदतिष्ठतु सोदीचीदिकुम् अधारुणकेतुर्मध्य उपादधात् एवाहि पूषन्निति ततो वै पूषोदतिष्ठतु सेयन्दिकुम् अधारुणकेतुरुपरिष्टादुपादधात् एवाहि देवा इति ततो देवमनुष्या पितरः गन्धर्वाप्सरसश्चोदतिष्ठन् सोर्ध्वादिको या विप्रुषो विपरापतन् ताभ्यो सुरारक्षागुंसि पिशाचाश्चोदतिष्ठन् तस्मात्ते पराभवन् विप्रभ्यो हिते समभवन् तदेशाभ्यनुक्ता आपो हयद्बृहतिर्गर्भमायन् दक्षं ददाना जनयन्ते स्वयंभुं तत इमेद्य सृज्यन्त सर्गा अद्भ्यो वा इदगुं समभूतं तस्मादिदगुं सर्वं ब्रह्म स्वयं वितिं तस्मादिदगुं सर्वगुं शिथिलमिवा ध्रुवमिवा भवतु प्रजापतिर्वावततु आत्मनात्मानं विदाय तदेवानुप्राविशतु तदेशाभ्यनुक्ता विधाय लोकान् विधाय भूतानि विधाय सर्वा प्रदिशो दिशश्च प्रजापतिप्रथमजारुतस्य आत्मनात्मानमभिसंविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्य तदेवानुप्रविशति य एवं वेद चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागुं रूपाणि मेघो विद्युतो तनयुत्नुर्वृष्टिः तान्वेवावरुन्धे आतपतिवर्ष्या गृह्णाति ता पुरस्तादुपदधाति एता वै ब्रह्मवच्छस्या आपः मुकत एव ब्रह्मवच्छसमवरुन्धे तस्मान्मुकतो ब्रह्मवच्छसितरः
कूप्या गृह्णाति ता दक्षिणत उपददाति एता वै तेजस्वीनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोऽर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपददाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतितिष्ठति वहन्तिर्गृह्णाति ता उत्तरत उपददाति ओजसा वा एता वहन्तिरिवोद्गतिरिव आकूजतिरिव धावन्तीः ओज एवास्योत्तरतो ददाति तस्मादुत्तरोद्धवोजस्वितरः सम्भार्या गृह्णाति तामद्य उपददाति ययं वै सम्भार्या अस्यामेव प्रतितिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपाददाति असौ वै पल्वल्या अमुष्यामेव प्रतितिष्ठति दिक्षुपददाति दिक्षु वा आपः अन्नं वा आपः अद्यो वा अन्नं जायते यदेवाद्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणा केतवो वातरशनां ऋषयो चिन्वन् तस्मादारुणकेतुकः तदेशाभ्यनुक्ता केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधाय समितिं शतशश्चैव सहस्रश्च प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद जानुदग्निमुत्तरवेदें खात्वा अपां पूरयति अपागुं सर्वत्वायां पुष्करपर्णगुं रुक्मं पुरुषमित्युपददाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वा वास्ति यावदेव ततो यावदेततो यावदेवास्ति तदवरुन्धे कूर्ममुपददाति अपामेवमेदमवरुन्धे अधो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्दिया इति वायुवस्वारश्मिपतयः लोकं पृढच्छिद्रं पृणां यास्तिस्रपरमजाः इन्द्रघोषावो वसुभिरेवाह्येवेति पञ्चशतय उपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं प्रणया द्वितीयामुपदधाति पञ्चपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परो रजः पादः विराज्येव प्रतितिष्ठति ययेतमग्निं चिनुते यवुचैनमेवं वेद अग्निं प्रणीयोपसमादाय तमभितयेत अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुष्वितिम् अदहस्माहारुणस्वायम्भुवः सावित्रः सर्वोऽग्नित्यनुषङ्गं मन्यामहे नानावा एतेषां वीर्याणि कमग्निं चिनुते सत्रियमग्निं चिन्वाणः कमग्निं चिनुते सावित्रमग्निं चिन्वाणः कमग्निं चिनुते नासिकेतमग्निं चिन्वाणः कमग्निं चिनुते चातुर्होत्रयमग्निं चिन्वाणः कमग्निं चिनुते वैश्वसृजमग्निं चिन्वाणः कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वाणः कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वाण इति वृषा वा अग्निः वृषाणो सग्स्पालयेत् हन्येतास्य यज्ञः तस्मान्नानुसज्यः सोत्तरवेदुषु क्रतुदुषिन्वीता उत्तरवेद्याग्निश्चीयते
प्रजाकामश्चिन्वीतां प्राजापत्यो वा एषोऽग्निः प्राजापत्या प्रजावान् भवति य एवं वेद पशुकामश्चिन्वीतां संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निञ्चिनुते पशुमान् भवति य एवं वेद वृष्टिकामश्चिन्वीताम् आपो वै वृष्टिः पर्जन्यो वर्षुको भवति य एवं वेद आमयावे चिन्वीताम् आपो वै भेषजमेवास्मै करोति सर्वमायुरेति अभिचरगश्चिन्वीतां वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति शृणुत एनं तेजस्कामो यशस्कामः ब्रह्मवच्छसकामः स्वर्गकामश्चिन्वीताम् एतावद्वा वास्ति यावदेततो यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वरुषति न धावेत् अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सुमोत्तपुरेशं कुर्यात् न निष्ठीवेत् न विवसनस्नायात् गुह्यो वा एषोऽग्निः एतस्याग्नेरनतिदाहाय न पुष्करपर्णानि हिरण्यं वादितिष्ठेत् एतस्याग्नेरनभ्यारोहाय न कूर्मस्यास्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निञ्चिनुते य उचैनमेवं वेद इमानुकं भुवनाशेषधेमां इन्द्रश्च विश्वे च देवाः यज्ञञ्च नस्त्वन्वञ्च प्रजाञ्च आदित्यैरिन्द्रः सह शेषधातु आदित्यैरिन्द्रः स गणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्ढीभवजमामुहुः सुखादेन्दुःखनिधनां प्रतिमुञ्चस्व स्वां पुरं मरीचयस्वायम्भुवा ये शरीराण्यकल्पयन् ते देहं कल्पयन्तो महतेक्यास्मतीरिषतो उत्तिष्ठतमा स्वप्ताम् अग्निमिच्छध्वं भारत राज्ञः सोमस्य तुप्तासः सूर्यो न सयुजोषसः सूर्येण सयुजोषसः युवासुवास अष्टाचक्रानवद्वारां देवानां पूरयोध्यां तस्यागुं हिरण्मयकोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च आयुक्केट्यं प्रजां ददुः विभ्राजमानागुं हरिणीं यशसा सम्परिवृतां पुरगं हिरण्मयीं ब्रह्मा विवेशपराजितां पराङ्गेत्यज्यामयीं पराङ्गेत्यनासकीं इह चामुत्र चान्वेतीं विद्वान् देवासुरानुभयानुं यत्कुमारीमन्द्रयते यद्योषिद्यत्प्रतिव्रताम् अरिष्ठै यत्किञ्च क्रियते अग्निस्तदनुवेधतीम् असृतासश्रुतासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता युवसह्यन्ते रश्मिभिः समुदीरिताः अस्मान् लोकादमुष्माश्च ऋषिभिर्हत्पृश्निभिः अपेतवेतविषसर्पतातः ये त्रस्थपुराणा ये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तं यमो ददाद्ववसानमस्मै नृपात्वर्यः अकृष्टा ये च कृष्टजाः कुमारेषु कनीनीषु जारिनीषु शयेहुताः रेतपीता आण्डपीताः अङ्गारेषु शयेहुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्मविलभं पितॄणाञ्च यमस्य च वरुणस्याश्विनोरग्नेः मरुताञ्च विहायसां
कामप्रयवणं मे अस्तु सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो रायोधनं पुत्रानापो देवीरिहायितां विशीर्ष्णीं गुद्रशीर्ष्णीं च अपेतो निरऋतगुंहतः परिबाधगुस्वेदकुक्षं निजगगुं सबलोदरं सतान्वाच्यायया सह अग्नेनाशय सन्दृशः ईर्ष्यासूये बुभुक्षां मन्यं कृत्याञ्च दीदिरे तदेन गगुं सुखावताम् अग्नेनाशय सन्दृशः पर्जन्याय प्रगायतां दिवस्पुत्राय मीडुषे स नो यवसमिच्छतु इदं वशः पर्जन्याय स्वराजे मृदो अस्त्वन्तरं तद्युयोतां मयो भूर्वातो विश्वकृष्णयः सन्त्वस्मै सुपिप्पलावोषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्वतां पर्जन्यपुरुषीणां पुनर्मामैत्येन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितुमां पुनर्द्रविणमयितुमां यन्मेद्यरेतपृथिवीमस्कानं यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वक्षसे यन्मे रेतप्रशिष्यते यन्म आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु अद्यस्तिरोदा जायतां तव वैश्रवणः सदा तिरोदेहि सपत्नान्नः ये अपोष्ण्यन्ति केचन त्वाष्ट्रीं मायां वैश्रवणः रदगुं सहस्रवन्धुरं पुरश्चक्रगुं सहस्रास्वम् आस्तायाहि नो बलिं यस्मै भूतानि बलिमावहन्ति धनङ्गावो हस्तिहिरण्यमस्वान् असामसुमतौ यज्ञियस्यां श्रियं बिभ्रतोन्नमुखीं विराजं सुदर्शने चक्रवञ्चे च मैनागे च महागिरौ शतद्वाट्टारगमन्तां सगंहार्यन्नगरन्तव इति मन्त्रः कल्पोतवोर्ध्वं यदि बलिगुं हरेतु हिरण्यनाभये वितुदये कौबेरायायं बलिः सर्वभूताधिपतये नम इति अथ बलिगुं हृत्वोपतिष्ठेत क्षत्रं क्षत्रं वै श्रवणः ब्राह्मणा वयग्स्मः नमस्ते अस्तु मामाहिगुंसीम् अस्मा प्रविश्यान्नमद्धीतिम् अततमग्निमादधीतां यस्मिन्नेतत्कर्म प्रयुञ्जीतां तिरोधा भूः तिरोधा भुवः तिरोधा स्वः तिरोधा भूर्भुवः स्वः सर्वेषां लोकानामाधिपत्ये सीदेतिम् अततमग्निमिन्धीतां यस्मिन्नेतत्कर्म प्रयुञ्जीतां तिरोधा भूः स्वाहा तिरोधा भुवः स्वाहा तिरोधा स्वः स्वाहा तिरोधा भूर्भुवः स्वः स्वाहा यस्मिन्नस्य काले सर्व आहुतिर्होता भवेयुः अभिब्राह्मणमुखीनां तस्मिन्नह्नः काले प्रयुञ्जीतां परस्वप्तजनद्वेपे मास्मप्रमाध्यन्तमाध्यापयेत् सर्वार्धाः सिद्ध्यन्ते एवं वेद क्षुध्यन्यतमजानतां सर्वार्धान् सिद्ध्यन्ते यस्ते विघातुको भ्राता ममान्तर्हृदये स्थितः तस्मा इममग्रपिण्डं जुहोमि समेद्धान्मा विवधीतं मयि स्वाहा राजाधिराजाय प्रसह्य साहिनीं नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणाय कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरसनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशे
संवत्सरमेतद्व्रतं चरेतो धौवामासौ नयमः समासेन तस्मिन् नयमविशेषाः त्रिसवणमुदकोपस्पर्शे चतुर्दकालपानमक्षस्यात् अहरहर्वा भक्षमस्नीयात् औदुम्बरेभिः सविद्युरग्निं परिचरेत् पुनर्मामयत्विन्द्रियमित्येतैनानुवाकेन उद्धृतपरिपूताभिरद्भिः कार्यं कुर्वीताम् असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाकाण्डऋषयः अरण्ये धीरन् भद्रं कर्णेभिर्दित्वे जपित्वा महानाम्नीभिरुदकगुं सर्गस्पर्श्यां तमाचार्यो दध्यात् शिवानस्यन्तमेत्योषधीरा लभते सुमृडीकेति भूमिम् एवमपवर्ग्ये धेनुर्दक्षिणाम् अगुं संवासक्षक्षौमम् अन्यद्वा शुक्लं यदा शक्तिवाम् एवग्गस्वाध्यायधर्मेण अरण्ये धीयीतं तपस्वी पुण्यो भवति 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 ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः।